वाचो वेगम मनसा क्रोध वेगम जिह्वा वेगम उदरोपस्त वेगम एतान् वेगान्यो विषहेत धीरा सर्वामपि मां पृथ्वीं च शिष्यत् अत्याहार प्रयासश्च प्रजल्पो नियमाग्रह जनसंघश्च लौल्यं च षड्भिर्भक्ति विनश्यति उत्साहानिश्चया धैर्यात् तत्तत्कर्म प्रवर्तनात् संगत्यागात् सतो वृत्ते षड्भिर्भक्ति प्रसिद्धति ददाति प्रतिगृहणाति गुह्यमख्याति प्रयच्छति भुङ्क्ते भोजयते चैव षड्विधं प्रीतिलक्षणम् कृष्णेति यस्य गिरितं मनसा ध्रियेता दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशान् शुश्रूषया भजनविज्ञमनन्यमन्या निन्दादिशून्यरिदमीक्षितसङ्गलभ्या दृष्टे स्वभावजनितैर्वपुषश्च दोषे न प्राकृतत्वमिह भक्तजनस्य पश्येत् गङ्गां भसां न खलु बुद्बुधपेण पङ्कै ब्रह्मद्रवत्वमपगच्छति नीरधर्मै स्यात् कृष्णनामचरितादिसितापि अविद्या पित्तोपतप्तरसनस्य नरोचिता किन्तु खलु सैव जुष्टा पित्तोपतप्तरसनस्य नरोचिकानु किन्त्वादरादनुदिनं खलु सैव जुष्टा साद्विक्रमा तद्गदा मूलहन्त्री तन्नामरूपचरितादिसितापि अविद्या तन्नामरूपचरितादिसुकीर्तनानु स्मृत्यो क्रमेण रसन मनसि नियोजा तिष्ठन् व्रजे तदनुरागी जनानुगामी कालं नयेदखिलम् इति उपदेशसारम् वैकुण्ठजनितो वरा मधुपुरी तत्रापि रासोत्सवाद् वृन्दारण्यमुदारपाणिरमनात् तत्रापि गोवर्धना राधाकुण्डमिहापि गोकुलपते प्रेमामृताप्लावनात् कुर्यादस्य विराजतो गिरितटे सेवां विवेकेन का कर्मिभ्यः परितो हरे प्रियतया व्यक्तिं ययुर्ज्ञानिनास्तेभ्यो ज्ञानविमुक्तभक्तिपरमा प्रेमैकनिष्ठास्तथा तेभ्यस्ता पशुपालपङ्कजदृशास्थाभ्योऽपि साराधिका प्रेष्ठा तत्त्वदियं तदीयसरसि तां नाशयेत् का कृती कृष्णश्च प्रणयवसति प्रेयसीभ्योऽपि राधा कुण्डं चास्य मुनिभिरभितास्तादृगे व्याधायि यत्प्रेष्टेरप्यलमसुलभं किं पुनर्भक्तिभाजां तत्प्रेमेदं सकृदपि सरः स्नातुराविष्करोति हरे कृष्ण दंडवत प्रणाम जय शिला प्रभुपाद से वाचो वेगम से वाचो वेगम वाचो वेगम मनता को देवीज दिवमी अने पाता वेगम एक विदान डांट सर्वाम पीमा पृथिवीं च शिष्यात् अत्याहार प्रयासश्च तान् मोटन्
ప్రజలకు నియమాగ్రహ రాచో వేగం మనసా అమ్మా క్రోధ వేగం జీవ వేగం ఉదరోపస్త వేగం ఏతాన్ వేగాన్యో విషహేత ధీరా సర్వామపి మాం పృథివీం చ శిష్యాత్. Did you tap on it?